इदानीं वेदान्तविषये उच्यते. वेदान्तिनां विषये यागादीनां क्षणविनष्टानां यागादीनां स्वर्गसाधनत्वं कथमिति वेदान्तरीत्या विचार्यते. अमुं सिद्धान्तं बादरायणः नाङ्गीकरोति. तथा हि ब्रह्मसूत्रेषु तृतीयाध्याये द्वितीयपाद अन्तिममधिकरणं फलाधिकरणं तत्र चत्वारि सूत्राणि फलमत उपपत्तेः श्रुतत्वाच्च धर्मञ्जयमिरतेव पूर्वं तु बादरायणो हेतुव्योपदेशात् इति इष्टानिष्टव्यामिष्टलक्षणं त्रिविधं कर्मफलं किं कर्मणः भवति इष्टं कस्यचित् कर्मणा इष्टं फलं भवति कस्यचित् कर्मणा अनिष्टं फलं भवति इष्टमिष्टम् अनिष्टं कस्यचित् कर्मणा भवति फलं भवति एतत् सर्वं किं कर्मणः भवति कर्माराधितात् ईश्वराद् इति सन्देहे ईश्वरादेव भवति उपपत्तेः स हि सर्वाध्यक्षः सृष्टिस्थितिसंहारान् विचित्रान् विदधत् देशकालविशेष अभिज्ञत्वात् कर्मिणां कर्मानुरूपं फलं सम्पादयति इति उपपद्यते फलम् अत उपपत्तेः इति. कर्मणस्तु अनुक्षणविनाशिनः कालान्तरभाविफलं भवति इति अनुपपन्नम् अथोच्येत माभूत् कर्मानन्तरं फलोत्पादः कर्मकार्यात् अपूर्वात् फलम् उत्पत्स्यते इति तदपि नोपपद्यते. अपूर्वस्य अचेतनस्य काष्ठलोष्टसमस्य चेतनेन अप्रवर्तितस्य प्रवृत्त्यनुपपत्तेः. फलार्थम् अपूर्वं कथं प्रवर्तेत अचेतनत्वात् अपूर्वसद्भावे प्रमाणाभावाच्च अर्थापत्तिः प्रमाणं मीमांसकैरुक्तम्. अर्थापत्तिः प्रमाणमिति चेन्न ईश्वरसिद्धे अर्थापत्तिः क्षयात्. ईश्वरः कश्चिदस्ति स एव फलं दास्यति अपूर्वं किमर्थमिति प्रथमसूत्रस्य अर्थः फलमत उपपत्तेः इति. न केवलम् उपपत्तेरेव ईश्वरं फलहेतुं कल्पयामः किं तर्हि श्रुतत्वाच्च अत्र मीमांसका ईश्वरं नाङ्गीकुर्वन्ति अतः अपूर्वं फलसाधनतया उक्तवन्तः. वेदान्तिनस्ति ईश्वरम् अङ्गीकुर्वन्ति इति ईश्वरेव फलं ददाति. न केवलम् उपपत्तेरेव ईश्वरः फलं फलहेतुः किं तर्हि श्रुतत्वाच्च श्रूयते हि स वा एष महानज आत्मा अन्नादः बहुदानः. अन्नादान अन्नं ददाति इति अन्नादः इति आङ्पूर्वकधातोः अन्नादः इति रूपं वस्तु वसुदानः वसुधनमपि स एव ददाति इत्यर्थः. अन्नादः अन्नप्रदः वसुदानः वसुप्रदः इति द्वितीयसूत्रार्थः. कर्मैव अपूर्वद्वारा फलं जनयति इति जैमिनिः स्वर्गकामो यजेत इति श्रुतेः उपपत्तेश्च ईश्वरः फलं ददाति इति तु अनुपपन्नम्. अविचित्रस्य कारणस्य विचित्रकार्यानुपपत्तेः वैषम्यनैघ्रण्यप्रसङ्गात् तदनुष्ठानवैयर्थ्यप्रसङ्गाच्च इति तृतीयसूत्रार्थः. श्रुतत्वाच्च इति ईश्वरेव फलं ददाति कर्मणः अपेक्षा नास्ति चेत् वैषम्यनैघ्रण्ये स्यात् अतः कर्मप्रसन्नः ईश्वरः फलं ददाति. बादरायणोस्तु ईश्वरः फलं ददाति चेत् पक्षपातः निर्दयत्वञ्च भवेत्. कर्मणस्य विनष्टत्वात् फलप्रदानशक्तिर्नास्ति अतः किं फलप्रदमिति शङ्कायां बादरायणः वदति पूर्वोक्तम् ईश्वरमेव फलहेतुं मन्यते. पूर्वं तु बादरायणम् अस्ति इति वर्तते. धर्माधर्मयोरभिः कालयितृत्वेन ईश्वरो हेतुर्व्यपदिश्यते फलस्य च धातृत्वेन. धर्माधर्मयोः कारयितापि सः फलस्यापि धाता सः इति श्रुतिः वदति. एष एव साधुकर्म कारयति लभते च ततः कामान् मयैव विहितान् इतान् इति. कर्मानुरूपफलदातृत्वात् न वैषम्यादयो दोषाः इति चतुर्थसूत्रार्थः. एवञ्च केवलं कर्म वा अपूर्वं वा चेतन अनधिष्ठितम् अचेतनम्
ಚೇತನ ಅನಧಿಷ್ಠಿತ ಕರ್ಮ ಅಪೂರ್ವಂಚ ಅಚೇತನಂಚ ಭವತಿ ತತ್ ಫಲಂ ಪ್ರಸೂತೆ ಇತ್ಯರ್ಥೆ ದುಷ್ಟವಿರುದ್ಧಂ ಯಥಾ ವಿನಷ್ಟಂ ಕರ್ಮ ನ ಫಲಂ ಪ್ರಸೂತೆ ದುಷ್ಟವಿರೋಧಾತ್ ಏವಂ ಇಹಾಪಿ ತಥಾ ದೇವಪೂಜಾತ್ಮಕ ಯಾಗ ದೇವತಾಂ ನ ಪ್ರಸಾದಯನ್ನೇ ಫಲಂ ಪ್ರಸೂತೆ ಇತ್ಯಪಿ ದುಷ್ಟವಿರುದ್ಧಂ ನಹಿ ರಾಜಪೂಜಾತ್ಮಕ ಆರಾಧನಂ ರಾಜಾನಂ ಅಪ್ರಸಾದ್ಯ ಫಲಾಯ ಕಲ್ಪತೆ ತಸ್ಮಾದ ದೃಷ್ಟಾನುಗುಣ್ಯಾಯ ಯಾಗಾದಿಭಿರಪಿ ದೇವತಾ ಪ್ರಸಕ್ತಿ ಉತ್ಪಾದ್ಯತೆ ತಥಾ ಚ ದೇವತಾ ಪ್ರಸಾದಾದೇವ ಸ್ಥಾಯಿನಃ ಫಲೋತ್ಪತ್ತೇರುಪಪತ್ತೇಃ ಕೃತಮಪೂರ್ವೇಣ ಏವಂ ಅಶುಭೇನಾಪಿ ಕರ್ಮಣ ದೇವತಾ ಕೋಪಃ ಶ್ರುತಿಸ್ಮೃತಿ ಸಿದ್ಧಃ ತತೇವ ಸ್ಥಾಯಿನಃ ಅನಿಷ್ಟಫಲಸಂಭವಃ ತಸ್ಮಾತ್ ದೇವತಾ ಪ್ರೀತಿಕೋಪ ಅತಿರಿಕ್ತಂ ಅಪೂರ್ವಂ ನಾಸ್ತಿ ಉಪಪತ್ತೇಃ ಪ್ರಮಾಣಸ್ಯ ಚ ಅಭಾವಾದಿತಿ ವೇದಾಂತಿನಾಂ ಮತಂ ಯತ್ತ್ವತ್ರಯಂ ತದೇ ಪುಣ್ಯ ಇತಿ ತತ್ವಮುಕ್ತಾಕಲಾಪೇ ವೇದಾಂತದೇಶಿಕಾಸ್ಯ ಪ್ರಾಹುಃ ದ್ವಾರಂ ತತ್ತತ್ಫಲಾಪ್ತೇಃ ಶ್ರುತಿಭಿರವಧೃತೌ ದೇವತಾ